नमस्कार। नमः संभवाय च मयो भवाय च नमः शंकराय च मयस्कराय च नमः शिवाय च शिवतराय च ईशान सर्वविद्यानामीश्वरं सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे असु सदा शिवोऽहं तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। अघोरेभ्यो वध घोरेभ्यो घोरतरेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकर्णाय नमो बलविकर्णाय नमो बलाय नमो बलप्रमथनाथनाय नमः सर्वभूतदमनाय नमो मनोमन्मनाय नमः। सद्योजातं प्रपद्यामि सद्योजाताय वै नमो नमः। भवे भवे नति भवे भवस्य मा भवोद्भावाय नमः। नमः सायं नमः प्रातर्नमो रात्या नमो दिवा भवाय च सर्वाय शोभाभ्ययामकरं नमः। यस्य निःश्वसितं वेदायो वेदो भयो अखिलं जगत् निर्ममेतमहं वन्दे विद्यातीर्थं महेश्वरम्। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुखे मामृतात्। सर्वो वै रुद्रस्य तस्मै रुद्राय नमो अस्तु गुरुसे वै रुद्र। सन्महो नमो नमः विश्वं भूतं भुवनं चैत्रं बहुधा जातं जायमानं च यतः सर्वो रुद्रस्य तस्मै रुद्राय नमो अस्तु।